Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Pratamam Dasakam, that is, glory of the Lord. Tatte Pratyagra Dharadhara Lalita Kalayavali Kelikaram Lavanyasyaikasaram Sukruti Janadrusham Purna Punyavataram Lakshmi Nishanka Leela Nilayanam Amrutasyanda Sandoham Antas Sinchat Sanchintakanam Vapuranukalaye Marutagara Natha Tatte Pratyagra Dharadhara Lalita Kalayavali Kelikaram Lavanyasyaikasaram Sukruti Janadrusham Purna Punyavataram Lakshmi Nishanka Leela Nilayanam Amrutasyanda Sandoham Antas Sinchat Sanchintakanam Vapuranukalaye Marutagara Natha Tatte Pratyagradharadhara Lalita Kalayavali Kelikaram Lavanyasyaikasaram Shukruti Janadrusham Purna Punyavataram Lakshmi Nishankalila Nilayanam Amrutasyanda Sandoham Antas Sinchat Sanchintakanam Vapuranukalaye Marutagaranatha Kashta te Shushti Cheshta Bahutara Bhavakedavaha Jeevabhajam Ityevam Purvamalochitam Ajita Maya Naivam Adya Abhijane No Chet Jeevaha Katham Va Madura Taramidam Tvatvapuhu Chidrasadram Netraihi Shotraischa Pitva Paramarasa Sudhambodhipure Rameran Kashta te Shushti Cheshta Bahutara Bhavakedavaha Jeevabhajam Ityevam Purvamalochitam Ajita Maya Naivam Adya Abhijane No Chet Jeevaha Katham Va Madura Taramidam Tvatvapuhu Chidrasadram Netraihi Shotraischa Pitva Paramarasa Sudhambodhipure Rameran
कष्टातेषुष्टिचेष्टा बहुतरभवकेदावः जीवभाजाम् इत्येवं पूर्वमालोचितम् अजितमया नैवम् अद्य अभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वत्वपुः चित्रसाद्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरेरमेरन् नम्राणां सन्निधत्से सततमपि पुरः तैः अनभ्यर्ति तानपि अर्थान् कामान् अजस्रं वितरसि परमानन्द सान्द्रां गतिं च इत्थं निःशेषलभ्यः निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटीद्रुमम् अभिलषति व्यर्थम् अर्थी व्रजोऽयम् नम्राणां सन्निधत्से सततमपि पुरः तैः अनभ्यर्ति तानपि अर्थान् कामान् अजस्रं वितरसि परमानन्द सान्द्रां गतिं च इत्थं निःशेषलभ्यः निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटीद्रुमम् अभिलषति व्यर्थम् अर्थी व्रजोऽयम् नम्राणां सन्निधत्से सततमपि पुरः तैः अनभ्यर्थितानपि अर्थान् कामान् अजस्रं वितरसि परमानन्द सान्द्रां गतिं च इत्थं निःशेषलभ्यः निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटीद्रुमम् अभिलषति व्यर्थम् अर्थी व्रजोऽयम् कारुण्यात् काम मन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यात् ईशतेन्ये जगति परजने स्वात्मनोऽपि ईश्वरस्त्वं त्वयि उच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्वीतभाग्याः त्वं च आत्माराम एवेति अतुल गुणगणाधार सौरे नमस्ते कारुण्यात् काम मन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यात् ईशतेन्ये जगति परजने स्वात्मनोऽपि ईश्वरस्त्वं त्वयि उच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्वीतभाग्याः त्वं च आत्माराम एवेति अतुल गुणगणाधार सौरे नमस्ते कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात्
ऐश्वर्याद् ईशतेऽन्ये जगति परजने स्वात्मनोऽपि ईश्वरस्त्वं त्वयि उच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्वीतभाग्याः त्वं च आत्मा राम एवेति अतुलगुणगणाधार सौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजो हराणां तेजस्संहारि वीर्यं विमलमपि यशः निःस्पृहैश्चोपगीतम् अङ्गासङ्गाः सदाश्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता तत् वातागारवासिन् मुरहर भगवच्चब्द मुख्याश्रयोऽसि। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजो हराणां तेजस्संहारि वीर्यं विमलमपि यशः निःस्पृहैश्चोपगीतम् अङ्गासङ्गाः सदाश्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता तत् वातागारवासिन् मुरहर भगवच्चब्द मुख्याश्रयोऽसि। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजो हराणां तेजस्संहारि वीर्यं विमलमपि यशः निःस्पृहैश्चोपगीतम् अङ्गासङ्गाः सदाश्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता तत्वातागारवासिन् मुरहर भगवच्चब्दमुख्याश्रयोऽसि। ॐ तत्सदिति श्रीमन्नारायणीये प्रथमं दशकं समाप्तम्। ॐ तत्सदिति श्रीमन्नारायणीये प्रथमं दशकं समाप्तम्। यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष श्रीकृष्ण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम।
तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.